वित्तमन्त्री अरुण जेटली ब्रूते यत् प्रशासनस्य निवेश प्रक्रिया निर्धारित कार्यक्रमानुसारि अग्रेसरति। भारतीय रिजर्व बैंकस्य अध्यक्षेण उदीरितं यत् महार्घतायाः नियन्त्रणाय मौद्रिकनीतिः सम्प्रति समुचितं मार्गमाश्रयति। ईराने तेहरानं निकषा यात्रिविमानं दुर्घटितं। विमानमारूढाः सर्वे 48 जनाः मृत्युम् उपगताः। विदेशमन्त्री सुषमा स्वराजः पूर्वैशिया देशीय विदेशमन्त्रिणाम् उपवेशनं सम्बोधयत्। साइबर स्पेस इति वैद्युतान्विक सञ्चारक्षेत्र विषये देशानां भूमिकायै स्वीकार्य मानदण्डस्य निर्धारणार्थं च आह्वयत्। अमेरिकीय प्रशासनेन इराके नागरिकाणां परित्राणाय चरमपन्थिषु भूयोऽपि 4 वायव्याक्रमणानि विहितानि। संयुक्तराष्ट्रसंघस्य महासचिवेन लोकप्रिय प्रशासनस्य संरचनायै इराकीय नेतारः समाहूताः। अपि च भगिनी भ्रात्रोः प्रेम्णः प्रतीकभूतं पर्वं रक्षाबन्धनम् अद्य अशेषेऽपि देशे सोल्लासं समायोज्यते। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च देशवासिभ्यो वर्धापनाः व्यतरन्। नमस्कारः, स्वागतमत्र भवतां सर्वेषाम् अस्मिन् संस्कृत दिवसावसरे अस्मिन् विशिष्ट संस्कृत वार्ता प्रसारणे। अहमस्मि सत्यप्रिया। सम्प्रति अद्यतन वार्ताः। वित्तमन्त्री अरुण जेटली सेबी इति भारतीय प्रतिभूति विनिमय मण्डलं सम्बोधितवान्। प्रशासनेन आयव्ययपत्रके निवेशस्य सांख्यिकीय विवरणं प्रस्तुतं। प्रोक्तं च यत् निवेश प्रक्रिया निर्धारित कार्यक्रमानुसारेण अग्रेसरति। अरुण जेटली न्यगादीत् यत् रिजर्व बैंकं विभिन्नानि तथ्यानि पुरस्कृत्य कुसीदमितानां विषये निर्णयं विदधाति। राजधान्यां नवदिल्ल्यां सेबी निदेशकमण्डलस्य उपवेशनं सम्बोधयन् असौ निवेशकानां मध्ये जागरूकता प्रसारणार्थं नूतनोपायानाम् आवश्यकतां प्रतिपादयत्। जेटली न्यगादीत् यत् बैंकेषु अवरुद्ध ऋणकारणात् तदीयेषु आर्थिक क्रियाकलापेषु मन्थरता विद्यते। वित्तमन्त्री अंशधन विपणौ पारदर्शित्वं प्रवर्तयितुं विपणौ लघुनिवेशकानां सहभागित्वं संवर्धयितुं च सद्यः पदक्षेपग्रहणाय सेबी मण्डलम् अध्यार्थयत्। एनपीएस के पीछे पिछले 2-3 वर्षों में जो थोड़े बढ़े हैं, जो अर्थव्यवस्था की स्थिति है, वो भी एक कारण था। रिजर्व बैंकस्य अधिशासकः जी रघुराम राजन अवादीत् यत् महार्घतां नियन्त्रयितुं मौद्रिकनीतिः सम्प्रति समुचिते मार्गे प्रवर्तते। भारतीय प्रतिभूति विनिमय मण्डलस्य उपवेशनानन्तरं सेबी मण्डलस्य अध्यक्षः यूके सिन्हा असूचयत् यत् अंशधन विपणौ मध्यस्थ व्यापारिणां कृते एकवारमेव पञ्जीकरणं भविष्यति। ईराने 48 यात्रिभिः संवृतं लघुविमानमेकं मेहराबाद विमानपत्तने दुर्घटितम्। ईरानस्य शासकीय प्रसारणमाध्यमानुसारि तवन विमानसेवा समवायस्य अस्य विमानस्य तेहरानं प्रति उड्डयनात् किञ्चित् कालानन्तरमेव दुर्घटनेयं सञ्जाता। मेहराबाद विमानस्थात्रं तेहरानस्य पश्चिमीये दिग्विभागे स्थितं विद्यते। तत्र सुरक्षासाहाय्यकार्याणि प्रचाल्यन्ते। अस्यां दुर्घटनायां सर्वे यात्रिणः कालग्रासीभूताः इत्याशङ्क्यते। सम्प्रति संस्कृतग्रामं प्रचलामः। तादृशं संस्कृतग्रामं यत्र सर्वेऽपि संस्कृतेन भाषन्ते अवलोक्यताम्। बंगलुरुतः प्रायेण 90-200 किलोमीटर दूरे डुंगा नद्याः तटे स्थितः मुत्तूर ग्रामः अवलोकनेन कश्चन साधारणो ग्रामः इव प्रतिभाति। परञ्चायं ग्रामः न केवलं भारते अपितु विश्वस्मिन् अपि विश्वे सर्वथा विलक्षणो ग्रामोऽस्ति। वृत्तमेतत् श्रुत्वा भवन्तः चकिताः भविष्यन्ति यदस्य ग्रामस्य सर्वेऽपि निवासिनः अद्यापि संस्कृतभाषयैव सर्वदा व्यवहरन्ति। संस्कृतं विलुप्तमिति कथनं च मिथ्या इति प्रमाणयन्ति। संस्कृतं नाम दैवीवाक् इति प्रसिद्धेयं देवभाषा अत्र सर्वैः सर्वाभीष्ट सारल्येन प्रयुज्यते।
भवतु नाम सः बालो युवा वृद्धो नरो नारी वा। सर्वाः मातरः अपि संस्कृतं जानन्ति, वदन्ति च, बालकाः अपि संस्कृतं वदन्ति, संस्कृतेन सम्भाषणं कुर्वन्ति, क्रीडन्ति, हसन्ति। डुंगा नद्यां पुण्यावगाहनार्थं समागन्तुकाः जनाः मन्त्रोच्चारणं कुर्वन्तो यदा जलावगाहनं कुर्वन्ति तदा अशेषोऽपि परिवेशः पवित्रानुभूति सम्भरितो भवति। मुत्तूर ग्रामस्य इदं वैशिष्ट्यं यदत्र सपादशतं ब्राह्मणानां 50 मुस्लिमानां 100 च अन्येषां वर्णानां गृहाणि सन्ति। परं च भाषादृष्ट्या अत्र सततं साम्यं वर्तते। सर्वेऽपि संस्कृतेन भाषन्ते, संस्कृतम् अवगच्छन्ति, अपि च अस्याः भाषायाः संरक्षणार्थं सर्वसम्भवोपायानुष्ठानार्थं प्रयत्नरताः तिष्ठन्ति। ततः आरभ्य उपविश्य संभाषण शिबिरं, संस्कृत अभ्यास वर्गः, संस्कृत प्रशिक्षण वर्गः, संस्कृत गोष्ठी, संस्कृत सभा, संस्कृत उपन्यासः, संस्कृत नाटकं, संस्कृत रूपकं, संस्कृत गीतम् इति एतत् सर्वं संस्कृत आन्दोलनं केवलं संभाषणं प्रचारः कर्तव्यः इति। अस्य ग्रामस्य निवासिनः तान् सर्वान् अपि संस्कृतं शिक्षयितुं कृतसङ्कल्पाः सन्ति, ये नाम संस्कृतं पठितुं भाषितुं च समीहन्ते। ग्रामेऽस्मिन् एका वेदपाठशाला अपि वर्तते। वेदपाठशालायां कक्षासु संस्कृत सम्भाषणमपि शिक्ष्यते। अस्य ग्रामस्य बालाः स्वीयाध्ययनस्य आरम्भम् एतासु कक्षासु एव कुर्वन्ति, अत एव ते सर्वे 4 वर्षमिते 5 वर्षमिते वा आयुषि वेदमन्त्रान् हितोपदेशस्य श्लोकांश्च हृद्गतान् कुर्वन्ति। मुखी जाता शर्करा चाश्मतां गता, सुभाषितरसस्याग्रे सुधा भीता दिवं गता, पृथिव्याशाणखण्डेषु रत्नसंज्ञा विधीयते, लालयेत् 5 वर्षाणि 10 वर्षाणि ताडयेत्, प्राप्ते तु 16 वर्षे पुत्रं मित्रवदाचरेत्, पापान् निवारयति योजयते हिताय, गुह्यं निगोहति प्रकटीकरोति, आपत्कञ्चन जहाति तत्काले सन्मित्ररक्षणमिदं प्रवदन्ति सन्तः। मुत्तूर ग्रामस्य वैशिष्ट्यमिदं मनसि निधाय प्रभाविता जनाः सुदूरेभ्यो दिग्विभागेभ्योऽत्र संस्कृत शिक्षणार्थम् आयान्ति। Here to learn more about the language Sanskrit and also Vedic Vedanta, Vedic philosophy and so on. I've come to this village called Mattur to study Sanskrit and to develop my innate interest for Sanskrit language. न केवलं देशस्य विभिन्न भागेभ्यो अपि तु विदेशेभ्योऽपि जनाः अत्र संस्कृत पठनार्थम् आयान्ति। To be one of the only places in the world still to speak Sanskrit on a day-to-day basis, all children from young toddlers to old people know how to converse in Sanskrit, and they practice it on day-to-day basis, where the parents speak to the younger ones in Sanskrit. So the tradition doesn't die out at all. अन्य भाषापेक्षया संस्कृत शिक्षणमस्ति अतितरां सरलम्। केवलं 500 शब्दानाम् अवगमनेन भाषाम् एनाम् अंजसा भाषितुं शक्यते। इदानीं सरलं संस्कृतं सम्भाषणं कर्तुं 500 पदानि पर्याप्तानि। 500 पदानि सम्भाषणे पर्याप्तानि। अस्माकं सामान्यो व्यवहारः लोके अहं गच्छामि, पठामि इत्यादि वाक्यानि, क्रियापदानि 100 न भवन्ति। संस्कृत भाषायाः लाभान् वर्णयन् अश्वत्थनारायण महोदयः कथयति, संस्कृतं संस्कृति युक्ता भाषा, हार्दा भाषा, अतः संस्कृताध्ययनेन हृदयं विशालं भवति, संस्कारयुक्तं भवति। अस्य ग्रामस्य निवासिनः संस्कृतम् अवगच्छन्ति, अतः सुदूरेभ्यो दिग्विभागेभ्यः जनाः संस्कृत शिक्षणार्थम् अत्र आयान्ति। इत्येव नास्ति अलम्, अपि तु ग्रामस्य पूर्णः परिवेशः संस्कृतमयोऽस्ति। कर्णाटकस्य मल्नाड् क्षेत्रस्य शिमोगा जनपदे स्थितस्य मुत्तूर ग्रामस्य परिवर्ति प्राकृतिकं सौन्दर्यमपि स्वीयं पूर्णं लावण्यं विकिरति। नारिकेलानि, इक्षुदण्डाः, धान्यवपननिरताः कृषकाः च सम्भूय एतादृशमद्वितीयं कार्यं कुर्वन्ति, यदर्थम् एतानि सर्वदैव स्मरिष्यन्ते। न केवलं
एतानि देवभाषाम् एनां भाषितभाषात्वेन प्रतिष्ठापयितुं सन्धारयितुं च प्रयतन्ते परं च एनां विस्तारयितुं इतः परं विकासयितुं च सततं श्राम्यन्ति। विश्ववारा संस्कृतिः अस्यां भाषायां निहिता अस्ति। अस्याः प्रत्येकमपि मन्त्रे प्रत्येकमपि श्लोके च इतिवृत्तं निगूहीतम्। प्राचीनाम् एनां भाषां सन्धारयितुं संरक्षितुम् एनां लोकप्रियां च विधातुं यथा एते प्रयतन्ते तेषां प्रयासोऽयं सुतरां स्तुत्योऽभिनन्दनीयो वर्धापनीयश्चास्ति। अथ अस्मिन् वार्ता प्रवाहे गृह्णीमो वयम् एकम् अल्पविरामम्। भवन्तः पश्यन्तः तिष्ठन्तु दूरदर्शनस्य संस्कृतवार्ताः। अमेरिकीय सैन्यैः उत्तरीये इराके ISIS इत्य उग्रवादिनो विरुध्य अनारतम् आक्रमणानि विधीयन्ते। योधकविमानैः ह्यो महती प्रत्यूषे आतङ्कवादिनां गुप्तस्थानानि आक्रान्तानि। विदेशमन्त्री सुषमा स्वराजः सबलं व्याहरत् यत् साइबर स्पेस इति वैद्युताण्विक संचारक्षेत्र विषये देशानां भूमिकाम् अधिकृत्य स्वीकार्यो मानदण्डः निर्धारितः स्यात्। एष च उद्गारः तया पूर्वैशिया देशीय विदेशमन्त्रिणाम् उपवेशनं सम्बोधयन्त्या प्रकाशितः। विदेशमन्त्री सुषमा स्वराजः म्यान्मारस्य नेपैताव नगरे समायोजितं 12 आसियान भारत विदेश मन्त्रिसम्मेलनं सम्बोधयन्ती अवदत् यत् सदस्यदेशानां मध्ये मानव संसाधनानां साधनानां च साधुतरोपयोगार्थं पारस्परिकः सम्पर्कः, व्यापारः, निवेशश्च नूनं प्रवर्धनीयः। सा भारत म्यान्मार थाईलैंड देशानां मध्ये पारगमन परिवहन सन्धेः शुभारम्भाय अपि परामर्शं प्रायच्छत्। श्रीमती स्वराजः उक्तवती यत् आगामि वर्ष यावत् आसियान समुदायस्य लक्ष्यप्राप्तये आसियान सदस्य देशानां मध्ये सहयोगः, क्रियाकलापश्च तीव्रगत्या प्रोत्साहनीयो भविष्यति, येन जनाः पर्यटनाय, व्यापाराय च परस्परम् अञ्जसा सम्पर्कं विधातुं पारयेयुः। सा व्यापारिको देशाय पारगमनानुमति सौविध्यस्य वर्धनमपि परम् आवश्यकं प्रतिपादितवती। स्वराजः अवादीत् यत् भारतम् आशास्ते यत् दक्षिणचीनसागरे क्रियाकलापैः सम्बद्धायां 2020 वर्षीय घोषणायां प्रस्तुतान् दिशानिर्देशान् प्रवर्तयितुं कार्याणि तीव्रगत्या अनुष्ठेयानि भविष्यन्ति, येन अस्यां दिशायां प्रगतिः स्यात्। तया उदीरितं यत् भारतम् एतदर्थं कस्यापि बलप्रयोगस्य विरोधिन्यां नीतौ स्थिरमस्ति। सम्मेलनम् अतिरिच्य विदेशमन्त्री फिलीपीन्स्, कनाडा, ऑस्ट्रेलिया देशानां विदेशमन्त्रिणः मेलितवती। उपवेशनावधौ एभिर्देशैः समं सा द्विपाक्षिक सम्बन्धान् अधिकृत्य सम्भाषणं व्यदधात्। केन्द्रीयान्वीक्षण विभागेन भारतीय औद्योगिक विकास बैंक द्वारा किंगफिशर विमान समवायं प्रति 950 कोटि रूप्यकाणां ऋणप्रदान प्रकरणस्य अन्वीक्षणम् आरब्धम्। बैंकम् एतत् तथोक्तरूपेण किंगफिशर विमान समवायस्य ऋणादान क्षमताम् अविचार्य तस्मै समवायाय ऋणं प्रायच्छत्। केन्द्रीयान्वीक्षण विभागीय सूत्राणाम् अनुसारेण बैंकम् एतत् सम्प्रति वित्तीय संकटं सम्मुखीकरोति। किंगफिशर विमान समवायाय ऋणप्रदान सम्बद्धानि कारणानि समुचिततया प्रत्युत्तरितुं बैंकमिदं विफलं जातम्। सूत्रैः संसूचितं यत् प्रकरणेऽस्मिन् किंगफिशर विमान समवाय प्रबन्धनस्य वरिष्ठाधिकारिणां भारतीय औद्योगिक बैंकस्य च मध्ये सम्बन्धस्य अन्वीक्षणं विधास्यते। संस्कृत सप्ताहस्य आरम्भेण सहैव देशे अनेके कार्यक्रमाः प्रकल्प्यन्ते। तेषु अन्यतमोऽस्ति संस्कृत दिवसः। आगच्छन्तु अवलोकयामः। पर्वणा सहैव संस्कृत दिवसो व्यापकतया समायोज्यते।
अवसरेऽस्मिन् अनेकविधाः शैक्षिकाः सांस्कृतिकाः विशिष्टाः सामाजिकाः धार्मिकाश्च कार्यक्रमाः आयोज्यन्ते। परं च हर्षप्रकर्षस्य विषयोऽयं संस्कृतानुरागिणां कृते यदैषमः संस्कृतसप्ताहः अशेषदेशे समामन्यते। भारतीय संस्कृत पत्रकार संघः दिवसत्रयपूर्वं नवदिल्ल्यां संस्कृत दिवसम् आयोजितवान्। अत्र संस्कृतस्य मुख्यातिथिपदं वरिष्ठ सांसदेन प्राक्तन केन्द्रीय मन्त्रिणा च श्रीमता शान्ताकुमारेण अलङ्कृतम्। अवसरेऽस्मिन् सुख्यातः पत्रकारः डॉक्टर लाला शंकर गयावालः, हिन्दू चेतनायाः प्राक्तन सम्पादकः डॉक्टर रामप्रकाश दासः, आचार्यः रवीन्द्रनागरः, डॉक्टर जीवनरामः, डॉक्टर ओम प्रकाश पाण्डेयः, श्री वेद शर्मा, श्री दिनेश चतुर्वेदी, डॉक्टर मोहम्मद हनीफ खान शास्त्री प्रभृतयः संस्कृत विद्वांसः संस्कृत पत्रकाराश्च सभाजिताः। अर्वाचीन संस्कृतं पत्रिकायाः लोकार्पणेन सहैव सिन्धी भाषायाः पुस्तकद्वयमपि अत्र लोकाय अर्पितम्। अनयोः अन्यतरं सिन्धी पुस्तकं वीणा श्रृंगी लेखिकया हौसलो इति अपरं काव्यसंग्रहं च शालिनी कवयित्र्या विरचितं वर्तते। अवसरेऽस्मिन् संस्कृत पत्र पत्रिकाणां प्रदर्शनी एका भाजपा सांसदेन डॉक्टर सत्यपाल सिंहेन समुद्घाटिता। प्रदर्शनीम् उद्घाट्य असौ न्यगादीत् यत् संस्कृत पत्र पत्रिकाणां प्रदर्शनी अतीव मनोरमा अपि च ज्ञानकरी वर्तते। स्वीयाभिभाषणे डॉक्टर सिंहः अवोचत् यत् संस्कृतस्य पठनलेखनाभ्यां सहैव सम्भाषणमपि अनिवार्यं स्यात्। शिक्षकाः कक्षासु संस्कृतमाध्यमेन संस्कृतं पाठयेयुः चेत् छात्राणाम् अतितरां हिताय कल्पिष्यते। यत्र संस्कृतं तत्र संस्कृतिः, यत्र संस्कृतं तत्र धर्मो, यत्र धर्मः तत्र सुखं शान्तिं प्रगतिश्च। भारतीय संस्कृत पत्रकार संघः संस्कृत दिवसावसरे अनेकेषां पुस्तकानां लोकार्पण पुरस्सरं तान् सांसदान् अपि सभाजितवान्, यैः षोडश्याः लोकसभायाः कृते संस्कृतेन शपथो गृहीतः। अध्यक्षपदात् भाषमाणः डॉक्टर रमाकान्त शुक्लः संघस्य भावि कार्यक्रमान् विस्तरेण विशदीकृतवान्। संस्कृत विद्वान् श्री लाल बहादुर शास्त्री राष्ट्रीय विद्यापीठस्य कुलपतिचरः डॉक्टर श्रीधर वासिष्ठः अवदत् यत् संस्कृतं सर्वेषां प्रियं स्यात् इत्येतदर्थं प्रयासाः परिनिष्ठित भावनयाः अस्माभिः सम्भूय अनुष्ठेयाः। अथ अस्मिन् वार्ता प्रवाहे गृह्णीमो वयम् एकम् अल्पविरामं। भवन्तः पश्यन्तः तिष्ठन्तु दूरदर्शनस्य संस्कृतवार्ताः। अद्य सम्पूर्णेऽपि देशे रक्षाबन्धनं पर्वं सोल्लासं समामन्यते। श्रावणमासस्य पूर्णिमातिथौ समायोज्यमिदं पर्वं भगिनी भ्रातृोः मध्ये प्रेम्णः प्रतीकभूतं विलसति। राष्ट्रपतिना, उपराष्ट्रपतिना, प्रधानमन्त्रिणा च समेताः नैके गणमान्याः एतत् पावनं पर्व उपलक्ष्य देशवासिभ्यो वर्धापनाः वितीर्णवन्तः। एभिः उत्सवोऽयं परिवारे समाजे च पारस्परिक सौहार्द संवर्धको वर्णितः। एष रक्षाबन्धनोत्सवः अद्य राष्ट्रपति भवनेऽपि सोत्साहम् आयोजितः। अवसरेऽस्मिन् बालाः राष्ट्रपतेः श्री प्रणब मुखर्जिनः करमूले रक्षासूत्राणि विन्यस्तवन्तः। रक्षाबन्धनस्य अवसरे प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनो निवासे अद्य प्रभूत संख्यायाम् एकत्रिताः बालिकाः तस्य करमूले रक्षाबन्धनं विहितवत्यः। अवसरेऽस्मिन् बालाः मोदिनः सम्माने गीतमपि प्रस्तुतवत्यः। बन्धनस्य पर्व अशेष देशे हर्षोल्लास पुरस्सरम् आमन्यते। रक्षाबन्धन पर्वावसरे भगिन्यो भ्रातॄणां करमूले
रक्षासूत्रं बद्ध्वा तिलकं विधाय स्वीय रक्षाहेतोः संकल्पमाचरितुं तान् अनुरुन्धन्ति। प्रधानमंत्री नरेंद्र मोदी दिल्ल्यां स्वीय आवासे रक्षाबंधन पर्व हर्ष प्रकर्ष पुरस्सरम् आयोजितवान्। समाजस्य विभिन्नवर्गीयाः जनाः प्रधानमन्त्रिणः करमूले रक्षासूत्राणि अबध्नन्। रक्षाबन्धनावसरे बालाः प्रधानमन्त्रिणं गीतानि श्रावितवन्तः, प्रधानमन्त्रितः आशीराशिं च गृहीतवन्तः। राखी के बदले में आप देश की रक्षा करना, इस राखी के बदले में आप देश की रक्षा करना। अपने प्रधानमंत्री से ही कहने का अधिकार है, ये रक्षाबंधन सबसे बड़ा त्योहार है। कटवा लो राखी बच्चों का ये तो प्यार है। प्रगति के पथ पर आगे बढ़ते जाना, दिल पर करना सबके राज, जन जन की हो तुम आवाज, सदा रहो तुम सबके साथ, शुभकामना देते हैं हम आज। रक्षाबन्धनावसरे वाराणसी वृन्दावनयोः अनेकाः विधवा महिलाः अपि प्रधानमन्त्रिणं रक्षासूत्रैः अबध्नन् तस्य सुखं समृद्धिं च अकामयन्त। केन्द्रीय अल्पसंख्यक कार्य मंत्री महाभागा नज़मा हेप्तुल्लाह प्रधानमन्त्रिणो गृहं गत्वा तं रक्षासूत्रैः अबध्नात्, अपि च शुभकामनाः व्याहरत्। साध्वी ऋतंभरापि प्रधानमन्त्रिणः आवासं गत्वा तस्य करमूले रक्षासूत्रम् अबध्नात्। रक्षाबंधन पर्वणि प्रधानमन्त्री नरेंद्र मोदी राष्ट्रवासिभ्यः शुभकामनाः व्याहरत्। रक्षाबंधनम् उपलक्ष्य गृहमन्त्रिणो राजनाथसिंहस्यापि दिल्लीस्थे आवासे जीजे कॉलोनी स्थितस्य विद्यालयस्य बालिकाः आगत्य तदीयं करमूलं रक्षासूत्रैः विभूषितवत्यः। जम्मू कश्मीरे विगतेभ्यः 44 दिवसेभ्यः प्रवर्तमाना अमरनाथ यात्रा अद्य समाप्तिं याति। तीर्थयात्रावधौ आतंकवाद्याक्रमणानां तर्जनासु सतीष्वपि अमरनाथ यात्रा पहलगाम मार्गेण सुचारुरूपेण प्राचलत्। पंजतरणीतो शिवदण्डस्य अर्थात् छड़ी मुबारकस्य पवित्र गुहायां सम्प्राप्तेः अनन्तरं श्रद्धालवः विशिष्टाम् अर्चनाम् अनुष्ठास्यन्ति। तदनु अस्याः यात्रायाः आधिकारिकरूपेण समापनस्य उद्घोषणा भविष्यति। यदा सम्पूर्णेऽपि देशे संस्कृतसप्ताहः सोल्लासं समायोज्यते, राजधान्यां दिल्ल्यां भारतसर्वकारस्य मानव संसाधन विकास मन्त्रालयः श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विद्यापीठं दिल्ली संस्कृत अकादमी च सम्भूय संस्कृतदिनम् आयोजितवन्ति। आयोजनेऽस्मिन् अनेके सुख्याताः संस्कृतविद्वांसः, प्राध्यापकाः, आचार्याश्च समुपस्थिताः आसन्। अत्रान्तरे दिल्लीस्थं स्वस्तिवाचनमिति वर्षचतुष्टयपूर्वं प्रतिष्ठार्पितं संस्कृतछात्राणां संघटनं दिल्ली विश्वविद्यालये, जवाहरलाल नेहरू विश्वविद्यालये च संस्कृतसंवर्धनार्थं प्रचाराभियानम् आयोजितवान्। वित्तमन्त्री अरुण जेटली ब्रूते यत् प्रशासनस्य निवेश प्रक्रिया निर्धारित कार्यक्रमानुसारी अग्रेसरति। भारतीय रिजर्व बैंकस्य अध्यक्षेण उदीरितं यन् महार्घतायाः नियन्त्रणाय मौद्रिकनीतिः सम्प्रति समुचितं मार्गमाश्रयति। ईराने तेहरानं निकषा यात्रिविमानं दुर्घटितं, विमानमारूढाः सर्वे 48 जनाः मृत्युम् उपगताः। विदेशमन्त्री सुषमा स्वराजः पूर्वैशिया देशीय विदेशमन्त्रिणाम् उपवेशनं सम्बोधयत्। साइबर स्पेस इति वैद्युताण्विक संचार क्षेत्र विषये देशानां भूमिकायै स्वीकार्य मानदण्डस्य निर्धारणार्थं च आह्वयत्। अमेरिकीय प्रशासनेन इराके नागरिकाणां परित्राणाय चरमपन्थिषु भूयोऽपि 4 वायव्याक्रमणानि विहितानि। संयुक्तराष्ट्रसंघस्य महासचिवेन लोकप्रिय प्रशासनस्य संरचनायै इराकीय नेतारः समाहूताः।
अपि च भगिनी भ्रात्रो प्रेम्णः प्रतीकभूतम् रक्षाबन्धनम् अद्य अशेषेऽपि देशे सोल्लासं समायोज्यते। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च देशवासिभ्यो वर्धापनाः व्यतरन्। एतत् प्रसारणानन्तरं संस्कृतपरिचर्चा अनुवर्तते। अनेन सहैव सम्पन्नताम् एति विशिष्टमिदं संस्कृतवार्ता प्रसारणं भवेत्। तावत् शुभं मङ्गलम्।